जद्दारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष्यं भवजलतरणीः सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनिमित्तं श्रीपतिर्वैष्णवानां शैवानां भैरवाक्ष्यं पशुपतिरिति जासाग्रतत्त्वो च शक्तिः बौद्धानां बुद्धरूपं ऋषभजतिवरं जैन।